आदित्यहृदयम्। ततो युद्धपरिश्रान्तम् समरे चिन्तयास्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुपस्थितम्। दैवतैश्च समागम्य द्रष्टुमभ्यागतो रणम् उपागम्याब्रवीद्रामम् अगस्त्यो भगवान् ऋषिः। राम राम महाबाहो शृणु गुह्यं सनातनम् येन सर्वानरीन् वत्स समरे विजयिष्यसि। आदित्यहृदयं पुण्यं सर्वशत्रुविनाशनम् जयावहं जपे नित्यम् अक्षयं परमं शुभम्। सर्वमङ्गलमाङ्गल्यं सर्वपापप्रणाशनम् चिन्ताशोकप्रशमनम् आयुर्वर्धनमुत्तमम्। रश्मिमन्तं समुद्यन्तं देवासुरनमस्कृतम् पूजयस्व विवस्वन्तं भास्करं भुवनेश्वरम्। सर्वदेवात्मकोऽह्येष तेजस्वी रश्मिभावनः एष देवासुरगणान् लोकान् पाति गभस्तिभिः। एष ब्रह्मा च विष्णुश्च शिवस्कन्दप्रजापतिः महेन्द्रो धनदः कालो यमः सोमोऽह्यपां पतिः। पितरो वसवः साध्या ह्यश्विनौ मरुतो मनुः वायुर्वह्निः प्रजा प्राणा ऋतुकर्ता प्रभाकरः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः। हरिदस्वः सहस्रार्चिः सप्त सप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान्। हिरण्यगर्भः शिशिरः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। व्योमनाथस्तमो भेदी ऋग्यजुः सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीथी प्लवङ्गमः। आतपीमण्डली मृत्युः पिङ्गळः सर्वतापनः कविर्विश्वो महातेजाः रक्तः सर्वभवोद्भवः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। नमः पूर्वाय गिरये पश्चिमायाद्रये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। नम उग्राय वीराय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय प्रचण्डाय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यायादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। तमोघ्नाय हिमघ्नाय शत्रुघ्नायामितात्मने कृतघ्नघ्नाय देवाय ज्योतिषां पतये नमः। तप्तचामीकराभाय हरये विश्वकर्मणे नमस्तमोऽभिनिघ्नाय रुचये लोकसाक्षिणे। नाशयत्येष वैभूतं तमेव सृजति प्रभुः पायत्येष तपत्येष वर्षत्येष गभस्तिभिः। एष सुप्तेषु जागर्ति भूतेषु परिनिष्ठितः एष चैवाग्निहोत्रं च फलं चैवाग्निहोत्रिणाम्। वेदाश्चक्रतवश्चैव क्रतूनां फलमेव च। यानि कृत्यानि लोकेषु सर्वेषु परमप्रभुः। येन मापत्सु कृच्छ्रेषु कान्तारेषु भयेषु च कीर्तयन् पुरुषः कश्चित् नावसीदति राघव। पूजयस्वैनमेकाग्रो देवदेवं जगत्पतिम्। एतत्त्रिगुणितं जप्त्वा युद्धेषु विजयिष्यसि। अस्मिन् क्षणे महाबाहो रावणं त्वं वधिष्यसि। एवमुक्त्वा तदागस्त्यो जगाम च यथागतम्। एतत् श्रुत्वा महातेजाः नष्टशोकोऽभवत्तदा। धारयामास सुप्रीतो राघवः प्रयतात्मवान्। आदित्यं प्रेक्ष्य जप्त्वा तु परं हर्षमवाप्तवान्। त्रिराचम्य शुचिर्भूत्वा धनुरादाय वीर्यवान्। रावणं प्रेक्ष्य हृष्टात्मा जयार्थं समुपागमत्। सर्वयत्नेन महता वधे तस्य धृतो भवतु। अध रविरवदन् निरीक्ष्य रामं मुदितमनाः परमं प्रहृष्यमाणः। निशिचरपति संक्षयं विदित्वा सुरगणमध्यगतो वचस्त्वरेति। इति श्रीवाल्मीकि विरचित श्रीमद् रामायणान्तर्गत आदित्यहृदयं समाप्तम्। श्री आदित्यकवचम्। अस्य श्री आदित्यकवचस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः, अनुष्टुप् छन्दः, आदित्यो देवता, श्रीं बीजं, नीं शक्तिः, सूं कीलकं, मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। ध्यानम् जपाकुसुमसङ्काशं द्विभुजं पद्महस्तकं सिन्दूराम्बरमाल्यं च रक्तगन्धानुलेपनं माणिक्यरत्नखचित सर्वाभरणभूषितं सप्ताश्वरथवाहं तु मेरुं चैव प्रदक्षिणं देवासुरवरैर्वन्द्यं घृणिभिः परिसेवितं ध्यायेत् सुवर्णाभं सूर्यस्य कवचं मुदा। घृणिः पातु शिरोदेशे सूर्यः पातु ललाटकम् आदित्यो लोचने पातु श्रुती पातु दिवाकरः घ्राणं पातु सदा भानुः मुखं पातु सदा रविः जिह्वां पातु जगन्नेत्रः कण्ठं पातु विभावसुः स्कन्धौ ग्रहपतिः पातु भुजौ पातु प्रभाकरः करावब्जकरः पातु हृदयं पातु नभोमणिः द्वादशात्मा कटिं पातु सविता पातु सग्धिनी ऊरू पातु सुरश्रेष्ठो जानुनी पातु भास्करः जङ्घे मे पातु मार्ताण्डो गुल्फौ पातु त्विषाम्पतिः पादौ दिनमणिः पातु पातु मित्रोऽखिलं वपुः। आदित्यकवचं पुण्यम् अभेद्यं वज्रसन्निभं सर्वरोगभयादिभ्यो मुच्यते नात्र संशयः। संवत्सरमुपासित्वा साम्राज्यपदवीं लभेत्। ध्यानम् अनेकरत्नसंयुक्तं स्वर्णमाणिक्यभूषणं कल्पवृक्षसमाकीर्णं कदम्बकुसुमप्रियम् अशेषरोगशान्त्यर्थं ध्यायेदादित्यमण्डलम् सिन्दूरवर्णाय सुमण्डलाय सुवर्णरत्नाभरणाय तुभ्यं पद्मादिनेत्रे च सुपङ्कजाय ब्रह्मेन्द्र नारायण शङ्कराय संरक्तचूर्णं ससुवर्णतोयं सकुङ्कुमाभं सकुशं सपुष्पं प्रदत्तमादाय च हेमपात्रे प्रशस्तनादं भगवन् प्रसीद। इति। श्रीपद्मपुराणे आदित्यकवचं सम्पूर्णम्। श्री आदित्य प्रातस्मरणम्। प्रातस्मरामि खलु तत् सवितुर्वरेण्यं रूपं हिमण्डलमृचोदतनुर्यजूंषि सामानि यस्य किरणाः प्रभवादिहेतुं ब्रह्मा हरात्मकमलक्ष्यम् अचिन्त्य रूपम्। प्रातर्नमामि तरणिं तनुमाङ्मनोभिः ब्रह्मेन्द्रपूर्वकसुरैर्नुतमर्चितं च वृष्टिप्रमोचनविनिग्रहेतुभूतं त्रैलोक्यपालनपरं त्रिगुणात्मकं च। प्रातर्भजामि सवितारमनन्तशक्तिं पापौघशत्रुभयरोगहरं परं च तं सर्वलोककलनात्मककालमूर्तिं संसारबन्धनविमोचनम् आदिदेवम्। श्लोकत्रयमिदं भानोः प्रातःकाले पठेत्तु यः सर्वं व्याधिविनिर्मुक्तः परं सुखमवाप्नुयात् इति आदित्य प्रातस्मरणम्। श्री आदित्यस्तोत्रम्। अस्य श्री भगवदादित्यस्तोत्रमहामन्त्रस्य अगस्त्यो भगवान् ऋषिः, अनुष्टुप् छन्दः, सूर्यनारायणो देवता, सूं बीजं, यं शक्तिः, मम कीलकं, मम आदित्यप्रसादसिद्ध्यर्थे जपे विनियोगः। आदित्याय अङ्गुष्ठाभ्यां नमः, अर्काय तर्जनीभ्यां नमः, दिवाकराय मध्यमाभ्यां नमः, प्रभाकराय अनामिकाभ्यां नमः, सहस्रकिरणाय कनिष्ठिकाभ्यां नमः, मार्ताण्डाय करतलकरपृष्ठाभ्यां नमः, आदित्याय हृदयाय नमः, अर्काय शिरसे स्वाहा, दिवाकराय शिखायै वषट्, प्रभाकराय कवचाय हुं, सहस्रकिरणाय नेत्रत्रयाय वंषट्, मार्ताण्डाय अस्त्राय फट्। ॐ भूर्भुवस्सुवरोमिति दिग्बन्धः। ध्यानम्। ध्यायेत् सूर्यमनन्तकोटिकिरणं तेजोमयं भास्करं भक्तानामभयप्रदं दिनकरं ज्योतिर्मयं शङ्करम् आदित्यं जगदीशमच्युतमजं त्रैलोक्यचूडामणिं भक्ताभीष्टवरप्रदं दिनमणिं मार्ताण्डमाद्यं शुभम्। ॐ कालात्मा सर्वभूतात्मा वेदात्मा विश्वतोमुखः जन्म मृत्युजरा व्याधि संसारभयनाशनः ब्रह्मस्वरूप उदये मध्याह्ने तु महेश्वरः अस्तकाले स्वयं विष्णुः त्रयीमूर्तिर्दिवाकरः एकचक्ररथो यस्य दिव्यः कनकभूषितः सोऽयं भवतु न प्रीतः पद्महस्तो दिवाकरः पद्महस्तः परं ज्योतिः परेशाय नमो नमः। अण्डयोनिर्महासाक्षी आदित्याय नमो नमः। कमलासन देवेश आदित्याय नमो नमः। धर्ममूर्तिर्दयामूर्तिः सत्त्वमूर्तिर्नमो नमः। सकलेशाय सूर्याय क्षान्तेशाय नमो नमः। क्षयापस्मारगुल्मादि दुर्दोषव्याधिनाशनं सर्वज्वरहरं चैव कुक्षिरोगनिवारणम्। एतत्स्तोत्रं शिवप्रोक्तं सर्वसिद्धिकरं परं सर्वसम्पत्करं चैव सर्वाभीष्टप्रदायकम्। इति आदित्यस्तोत्रं सम्पूर्णम्। श्री सूर्याष्टोत्तरशतनामस्तोत्रम्। अरुणाय शरण्याय करुणारससिन्धवे असमानबलायार्तरक्षकाय नमो नमः। आदित्यायादिभूताय अखिलागमवेदिने अच्युतायाखिलज्ञाय अनन्ताय नमो नमः। इनाय विश्वरूपाय इज्यायेन्द्राय भानवे इन्दिरामन्दिराप्ताय वन्दनीयाय ते नमः। ईशाय सुप्रसन्नाय सुशीलाय सुवर्चसे वसुप्रदाय वसवे वासुदेवाय ते नमः। उज्ज्वलायोग्ररूपाय ऊर्ध्वगाय विवस्वते उद्यत्किरणजालाय हृषीकेशाय ते नमः। ऊर्जस्वलाय वीराय निर्जयाय जयाय च ऊरुद्वयाभावरूपयुक्तसारथये नमः। ऋषिवन्द्याय ऋक्खन्त्रे वृक्षचक्रचराय च ऋजुस्वभावचित्ताय नित्यस्तुत्याय ते नमः। रूकारमातृकावर्ण रूपायोज्ज्वलतेजसे वृक्षाधिनाथमित्राय पुष्कराक्षाय ते नमः। लुप्तदन्ताय शान्ताय कान्तिदाय घनाय च कनत्कनकभूषाय खद्योताय नमो नमः। लूनिताखिलदैत्याय सत्यानन्दस्वरूपिणे अपवर्गप्रदायार्थशरण्याय नमो नमः। एकाकिने भगवते सृष्टिस्थित्यन्तकारिणे गुणात्मने घृणिभृते बृहते ब्रह्मणे नमः। ऐश्वर्यदाय शर्वाय हरिदश्वाय शौरये दशदिक्सम्प्रकाशाय भक्तवश्याय ते नमः। ओजस्कराय जयिने जगदानन्दहेतवे जन्ममृत्युजराव्याधिवर्जिताय नमो नमः। उच्चस्थानसमारूढरथस्थायासुरारये कमनीयकरायाब्जवल्लभाय नमो नमः। अन्तर्बहिःप्रकाशाय अचिन्त्यायात्मरूपिणे अच्युतायामरेशाय परस्मै ज्योतिषे नमः। अहस्कराय रवये हरये परमात्मने तरुणाय वरेण्याय ग्रहाणां पतये नमः। ॐ नमो भास्करायादिमध्यान्तरहिताय च सौख्यप्रदाय सकलजगतां पतये नमः। नमः सूर्याय कवये नमो नारायणाय च नमो नमः परेशाय तेजोरूपाय ते नमः। ॐ श्रीं हिरण्यगर्भाय ॐ ह्रीं सम्पत्कराय च ॐ ऐं इष्टार्थदायास्तु प्रसन्नाय नमो नमः। श्रीमते श्रेयसे भक्तकोटिसौख्यप्रदायिने निखिलागमवेद्याय नित्यानन्दाय ते नमः। यो मानवः सन्ततमर्कमर्चयन् पठेत् प्रभाते विमलेन चेतसा इमानि नामानि च तस्य पुण्यम् आयुर्धनं धान्यमुपैति नित्यम्। इमं स्तवं देववरस्य कीर्तयेत् शृणोति योऽयं सुमनास्तमाहितः समुच्यते शोकदवाग्निसागरात् लभेत सर्वान् मनसो यथेप्सितान्। इति श्रीमदथर्वणरहस्ये सूर्याष्टोत्तरशतनामस्तोत्रं सम्पूर्णम्। श्रीसूर्यमण्डलाष्टकम्। नमस्तवित्रे जगदेकचक्षुषे जगत्प्रसूतिस्थितिनाशहेतवे त्रयीमयाय त्रिगुणात्मधारिणे विरिञ्चि नारायण शङ्करात्मने। यन्मण्डलं दीप्तिकरं विशालं रत्नप्रभं तीव्रमनादिरूपं दारिद्र्यदुःखक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं देवगणैः सुपूजितं विप्रैस्तुतं भावनमुक्तिकोविदं तं देवदेवं प्रणमामि सूर्यं पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं ज्ञानघनत्वगम्यं त्रैलोक्यपूज्यं त्रिगुणात्मरूपं समस्ततेजोमयदिव्यरूपं पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं गूढमतिप्रबोधं धर्मस्य वृद्धिं कुरुते जनानां यत्सर्वपापक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं व्याधिविनाशदक्षं यदृग्यजुस्सामसु सम्प्रगीतं प्रकाशितं येन च भूर्भुवस्वः पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं वेदविदो वदन्ति गायन्ति यच्चारणसिद्धसङ्घाः यद्योगिनो योगजुषां च सङ्घाः पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं सर्वजनेषु पूजितं ज्योतिश्च कुर्यादिह मर्त्यलोके यत्कालकल्पक्षयकारणं च पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं विश्वसृजां प्रसिद्धम् उत्पत्तिरक्षाप्रलयप्रगल्भं यस्मिन् जगत् संहरतेऽखिलं च पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। यन्मण्डलं सर्वगतस्य विष्णोः आत्मा परं धाम विशुद्धतत्त्वं सूक्ष्मान्तरैर्योगपथानुगम्यं पुनातु मां तत्सवितुर्वरेण्यम् पुनातु मां तत्सवितुर्वरेण्यम्। इति श्रीसूर्यमण्डलाष्टकं सम्पूर्णम्। Shri Surya Namaskara Mantras. Chanting the following Surya Namaskara Mantras, you have to prostrate to Surya Bhagavan. This is a prayer to Lord Sun to immediately cure you from any disease or diseases you are suffering from. Kshipram Vyadhi Vinashaya Bhaskaraya Namo Namaha is the prayer repeated. Janmantara Krutairdoshaih Sharire Samupasthitaah Jwara Pida Tadudbhuta Deha Pida Nivurtaye Kshipram Vyadhi Vinashaya Bhaskaraya Namo Namaha Apasmara Gadopeta Deha Pida Nivurtaye Kshipram Vyadhi Vinashaya Bhaskaraya Namo Namaha Kshayam Vyadhi Samakranta Deha Chinta Nipiditah Kshipram Vyadhi Vinashaya Bhaskaraya Namo Namaha Kushtha Pida Parikshinah Shariram Vyadhi Badhitah Kshipram Vyadhi Vinashaya भास्कराय नमो नमः। जलोदरगदाक्रान्त नितान्तक्लिन्नमानसः क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। पाण्डुरोगसमाक्रान्त शुष्कीभूतशरीरवान् क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। मारीमसूचि प्रभृति सर्वरोगनिवृत्तये क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। व्रणं व्याधिमहापीडा नितान्तक्लिन्नमानसः क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। वातोष्णपैत्यप्रभृति व्याधिबाधानिपीडितः क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। सर्वसम्पत्प्रदानाय समर्थोषितरूत्तमा क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। सर्वयज्ञक्रियारम्भ साधनोषि महातरो क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। ब्रह्मविष्णुस्वरूपोऽसि सर्वदेवमयोह्यसि क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। ऋग्यजुस्सामरूपोऽसि सर्वशास्त्रमयोह्यसि क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। पिशाचादिमहाभूतैः सदा पीडितमानसः क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। ब्रह्मराक्षसपीडादि दूरीकरणशक्तिमन् क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। सर्वतीर्थमयो वृक्षः अश्वत्थ इति च स्मृतः क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। परप्रयोगजातायाः पीडायाः क्लिन्नमानसः क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। सर्वामयनिवृत्त्यै त्वं समर्थोऽसि तरूत्तमा क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। दुःस्वप्नदुर्निमित्तादि दोषसङ्घनिवृत्तये क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। भवार्णवनिमग्नस्य समुद्धरणशक्तिमन् क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। पापानिलप्रदग्धस्य शान्त्यै विपुलवारिदा क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। सर्वं व्रतविधानाच्च सर्वदेवाभिपूजनात् गवां कोटिप्रदानेन यत्फलं लभते जनाः क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। तत्सर्वं लभते मर्त्यो नमस्कृत्य दिवाकरम् क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। सुमङ्गलीत्वसौभाग्य सौशील्यादिगुणाप्तये क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। भक्तानां ते यद्यदिष्टं तत्सर्वं सफलं कुरु क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। दिवाकर नमस्तुभ्यं पाप अज्ञानप्रणाशन क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नारायणः परं ज्योतिः आत्मा नारायणः परः नारायणः परं ब्रह्म नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नारायणपरो देवो धाता नारायणः परः नारायणः परं ध्याता नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नारायणः परं धाम ध्यानं नारायणः परः नारायणः परो धर्मो नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नारायणः परो देवो विद्या नारायणः परः। विश्वं नारायणः साक्षात् नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नारायणाद्विधिर्जातो जातो नारायणाद्भवः। जातो नारायणादिन्द्रो नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। रविर्नारायणस्तेजः चन्द्रो नारायणो मनः। वह्निर्नारायणः साक्षात् नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नारायणमुपास्यः स्यात् गुरुर्नारायणः परः। नारायणः परो बोधो नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नारायणः फलं मुख्यं सिद्धिर्नारायणः परः। हरिर्नारायणः शुद्धिर्नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। निगमागमवेदान्त कल्याणगुणवारिधे नारायण नमस्तेऽस्तु नरकार्णवतारका। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। जन्म मृत्युजरा व्याधि पारतन्त्र्यादिभिः सदा दोषैरस्पृष्टरूपाय नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। वेदशास्त्रार्थविज्ञानसाध्य भक्त्येकगोचर नारायण नमस्तेऽस्तु मामुद्धर भवार्णवात्। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नित्यानन्दमहोदार परात्परजगत्पते नारायण नमस्तेऽस्तु मोक्षसाम्राज्यदायिने। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। आब्रह्मस्तम्भपर्यन्तम् अखिलात्ममहाश्रया सर्वभूतात्मभूतात्मन् नारायण नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। पालिताशेषलोकाय पुण्यश्रवणकीर्तन नारायण नमस्तेऽस्तु प्रलयोदकशायिने। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। निरस्तसर्वदोषाय भक्त्यादिगुणदायिने नारायण नमस्तेऽस्तु त्वां विना न हि मे गतिः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। धर्मार्थकाममोक्षाख्य पुरुषार्थप्रदायिने नारायण नमस्तेऽस्तु पुनस्तेऽस्तु नमो नमः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। आदित्यः सविता सूर्यः खगः पूषा गभस्तिमान् सुवर्णसदृशो भानुः हिरण्यरेता दिवाकरः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। हरिदश्वः सप्तसप्तिर्मरीचिमान् तिमिरोन्मथनः शम्भुः त्वष्टा मार्ताण्ड अंशुमान्। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। हिरण्यगर्भः शम्भुः तपनो भास्करो रविः अग्निगर्भोदिते पुत्रः शङ्खः शिशिरनाशनः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। व्योमनाथस्तमो भेदो ऋग्यजुस्सामपारगः घनवृष्टिरपां मित्रो विन्ध्यवीधीप्लवङ्गमः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। आतपीमण्डली मृत्युः पिङ्गलः सर्वतापनः रविर्विश्वो महातेजा रक्तः सर्वभवोद्भवः क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नक्षत्रग्रहताराणाम् अधिपो विश्वभावनः तेजसामपि तेजस्वी द्वादशात्मन्नमोऽस्तु ते। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नमः पूर्वाय गिरये पश्चिमे गिरये नमः। ज्योतिर्गणानां पतये दिनाधिपतये नमः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। जयाय जयभद्राय हर्यश्वाय नमो नमः। नमो नमः सहस्रांशो आदित्याय नमो नमः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। नम उग्राय भीमाय सारङ्गाय नमो नमः। नमः पद्मप्रबोधाय मार्ताण्डाय नमो नमः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। ब्रह्मेशानाच्युतेशाय सूर्यादित्यवर्चसे भास्वते सर्वभक्षाय रौद्राय वपुषे नमः। क्षिप्रं व्याधिविनाशाय भास्कराय नमो नमः। सूर्याष्टकम्। आदिदेव नमस्तुभ्यं प्रसीद मम भास्कर। दिवाकर नमस्तुभ्यं प्रभाकर नमोऽस्तु ते। सप्ताश्वरथमारूढं प्रचण्डं कश्यपात्मजं श्वेतपद्मधरं देवं तं सूर्यं प्रणमाम्यहम्। लोहितं रथमारूढं सर्वलोकपितामहं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। त्रैगुण्यं च महासूरं ब्रह्मविष्णुमहेश्वरं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। बृंहितं तेजसां पुण्यं वायुमाकाशमेव च प्रभुं च सर्वलोकानां तं सूर्यं प्रणमाम्यहम्। बन्धूकपुष्पसङ्काशं हारकुण्डलभूषितं एकचक्रधरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं लोककर्तारं महातेजप्रदीपनं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। तं सूर्यं जगतां नाथं ज्ञानविज्ञानमोक्षदं महापापहरं देवं तं सूर्यं प्रणमाम्यहम्। सूर्याष्टकं पठेन्नित्यं ग्रहपीडाप्रणाशनम् अपुत्रो लभते पुत्रं दरिद्रो धनवान् भवेत्। इति श्रीसूर्याष्टकं सम्पूर्णम्। आदित्यहृदयम्। ततो युद्धपरिश्रान्तं समरे चिन्तया स्थितम् रावणं चाग्रतो दृष्ट्वा युद्धाय समुप।